अथ श्री हरि कवचम् भक्ति धर्मात्मजं कृष्णं विजेन्द्र कुलभूषणं सावर्णिगोत्र तिलकं वन्दे सद्धर्मरक्षकं योगीन्द्र दुश्चराचारं सर्वसाधुगुणालयं कन्दर्पदर्पदलनं नैष्ठिकव्रतपोषकम् प्रणतार्तिहरं स्वामि सहजानन्दमच्युतम् नारायणमुनिं नौमि भक्तिहर्षविवर्धनम् वर्णिराजं नमस्कृत्य श्रीहरिं धर्मनन्दनम् नित्यानन्दमुनिर्वक्ष्ये वर्महर्यात्मकं शुभम् अस्य श्रीहरिकवचस्तोत्रमालामन्त्रस्य व्यासमुनिर्षिः अनुष्टुप्छन्दः भक्तिधर्मनन्दनः श्रीहरिर्देवता भक्तिधर्मविवर्धन इति कीलकम् धर्मरक्षक इति बीजम् बृहद्रतधर इति शक्तिः मम सकलमनोरथसिद्ध्यर्थे जपे विनियोगः अथ करन्यासः ॐ श्रीहरिकृष्णाय नमोऽङ्गुष्ठाभ्यां नमः भक्तिधर्मात्मजाय नमस्तर्जनीभ्यां नमः ॐ श्रीहरये नमो मध्यमाभ्यां नमः ॐ श्रीकृष्णाय नमो नामिकाभ्यां नमः ॐ श्रीनीलकण्ठाय नमः कनिष्ठिकाभ्यां नमः ॐ श्रीस्वामिनारायणाय नमः करतलकरपृष्ठाभ्यां नमः इति करन्यासः अथ षडङ्गन्यासः श्रीहरिकृष्णाय नमो हृदयाय नमः ॐ श्रीभक्तिधर्मात्मजाय नमः शिरसे स्वाहा ॐ श्रीहरये नमः शिखायै वषट् ॐ श्रीकृष्णाय नमः कवचाय हुम् श्रीनीलकण्ठाय नमो नेत्राभ्यां वौषट् ॐ श्रीस्वामिनारायणाय नमोऽस्त्राय फट् इति षडङ्गन्यासः अथ ध्यानम् श्रीकृष्णं पुरुषोत्तमं वृषसुतं वर्णीन्द्रमीशेश्वरम् तुङ्गे पीठपरे स्थितं सुखकरं सद्भक्तवृन्दार्चितम् कारुण्यामृतसागरं मुनिवरैः संसेवितां हृद्वयम् स्मेरास्यं सितसूक्ष्मवाससमहं ध्यायामि धर्मप्रियम् दिशं रक्षतु मे प्राचीं पुण्यश्रवणकीर्तनः यमदूतापितस्वीयो दिशं मे पातु दक्षिणा भक्ता सद्वासनोच्छेत्ता पातु प्राचेतसीं दिशं सौम्यां दिशमवतु मेच्छा रामाग्रजो मुनिः ईशानीं सहजानन्दो विदिशं परिरक्षतु
आग्नेयीं दिशमव्यान्मेनैरृतिं हनुमत्प्रियः प्रणतार्तिहरः पातु वायवीं विदिशं च मे दिशमूर्ध्वामवतु मे सर्वमङ्गलदर्शनः धार्मिको ज्योतिषं पातु धर्मिपक्षः सुहृत्सताम् प्रातः पातु हरिर्मान्तु कृष्णासङ्गगवेवतु निरीशमत खण्डो व्यात् प्राह्ने धर्मप्रपोषकः विप्रापराध सहनो मध्याह्ने वतु केशवः ब्रह्मनिन्दाश्रवः खेदोपराह्ने वतु माधवः विप्रात्मा भक्तवशगः सायाह्ने वतु दुष्टः निशीथेवतु सर्वात्मा धर्मसर्गप्रपोषकः भक्तिधर्मकृतानन्दो पररात्रे वृषप्रियः कृतदुर्गपुरा वासोऽनुसन्ध्यं परिरक्षतु मुकुन्दसेवा सन्तुष्टो जले रक्षतु मां सदा भक्तिधर्माराधितो मां स्थलेषु परिरक्षतु सावर्णिगोत्रतिलकः खेवतु नैष्ठिकाग्रणीः महादुर्गे वने घोरे ह्यग्नौ वा पर्वते द्रुमे सङ्ग्रामे सङ्कटे घोरे सागरे वतु मां स्वभूः हरिकृष्णः शिरः पातु ललाटं भक्तिनन्दनः धार्मिको मे मुखं पातु कर्णौ मे भक्तवल्लभः नैश्चिकेन्द्रो हनुं पातु भ्रूयुग्मं मे वृषात्मजः भक्तिधर्मात्मजो नेत्रे नासिकां मे तपोधनः ओष्ठौ मे सिद्धदर्पघ्नो जिह्वां पातु महामुनिः पातु दन्तान्नीलकण्ठः कपोलौ प्रियदर्शनः हरिप्रसादहर्षाभ्यः कण्ठं पातु सदा मम स्कन्धौ मे रक्षतु स्वामी भुजौ मे निर्जितेन्द्रियः पूर्वरौ मे करौ पातु कराग्राणि च सामगः रामप्रतापावरजो हृदयं पातु सर्वदा योगेन्द्रदुश्चराचारः कुक्षिं पातु महामतिः पुरःस्थलं महायोगी धर्मपत्नी स्तनन्धयः कन्दर्पदर्पदलनो जठरं पातु धर्मजः स्वामिनारायणो नाभिं भक्तकल्पमहीरुहः कृशोद्धवाध्वसम्पोष्टा पार्श्वौ मे पातु सर्वथा नारायणमुनिः पृष्ठं सत्सङ्गिजनवल्लभः वर्णिराजः कटिं पातु सर्वसाधुगुणालयः साधुप्रियो वदगुह्यं सद्धिनी भक्तवश्यकः ऊरो ब्रह्मण्यदेवो मे जानुनी धर्मधारकः स्त्र्यङ्गगन्धासहो जङ्घे गुल्फौ मे धर्मनन्दनः भक्तिहर्षप्रदः पादौ पादौ पादाङ्गुलीस्तथा सर्वाङ्गानि भयत्राता रोमाणि पातु मे विभुः नानाभक्तजनानन्दः पातु सर्वेन्द्रियाणि मे प्राणान् पातु हृषीकेशश्चित्तं मे माधवोऽवतु नरनारायणो बुद्धिं मनो मे वतु केशवः वृन्दावनेन्दुरात्मानं पातु मे धर्मवल्लभः चितनिद्रः प्रमादाच्च निद्रायाः पापमूलतः सर्वश्रेयो विनाशिन्याः पातु दारिद्र्यमातृतः सच्छास्त्रानुगतप्रज्ञो गर्वान्नारायणोऽवतु योगेश्वरो योगभ्रंशात् कर्मबन्धान्मुनीश्वरः निष्कामः पातु मां कामात् सर्वश्रेयो विघातकात् क्रोधदावानलात् पातु चिदक्रोधोदयालयः लोभादिदोषघटिता मां पातु लोभलुब्धकात् रक्षतु मां चिदस्वादः प्रबलाद्रसनेन्द्रियात् निर्मानोऽवतु मां मानात् सर्वसद्गुणदूषणात् स्पृहाया निःस्पृहः पातु सर्वदुःखपयोनिधेः निःस्नेहोऽवतु मां स्नेहाद्देहदैहिकसम्भवात् निर्मदो मदसर्पान् मां पातु सन्मार्गभ्रंशकात् दम्भात् पातु दम्भहीनः सन्मण्डलपरायणः निर्मत्सरो मत्सरान् मां रक्षतु वृषनन्दनः
स्थितं व्रजन्तमासीनं पिबन्तं चक्षतं हरिः भक्तिधर्मकृतानन्दशयानं पातु दुःखः प्रमत्तमप्रमत्तं वा पतन्तं स्खलितं तथा छिक्कयन्तं जृम्भमाणं निद्रितं तन्द्रिसंयुतं गृहान्तरगतं द्वास्थये मां बाधितुमुद्यताः तान् सर्वान्नाशयत्वाशु सर्वयन्ताद्भुतक्रियः मकार पञ्चकोच्छेत्त्वा पातु दुःसङ्गतः सदा कौण्डनास्तिकशाक्तेभ्यः शुष्कज्ञानिभ्य एव माम् अज्ञानाज्ञानदः पातु कृष्णभक्त्यपराधतः सन्मण्डलावासरुचिः पातु मां योगवित्तमः देवापराधतो मार्गे मां पातु धर्मवित्तमः सदाचारच्युतेरव्याद्भक्तिधर्मनिषेवितः कलेः कालमलात् पातु द्विजेन्द्रकुलभूषणम् जनापवादतो भक्तिधर्माराधितपत्कजः देहाभिमानतो रक्षेद्भक्तिधर्मतपः फलम् मोहात्कुतर्कतः पातु स्वप्रतापक्षितासुरः निर्द्वन्द्वो द्वन्द्वतः पातु सुखदुःखादिसंज्ञकात् तृष्णामहार्णवात् पातु निष्परिग्रह ईश्वरः ग्रहेभ्यः पातु विप्रेन्द्रः सर्वग्रहभयङ्करः केतुभ्यः क्रूरदृष्टिभ्यो योगी योगज्ञसन्नतः शारीरान्मानसात् दुःखादाधिव्याधिसमाह्वयात् ऊर्ध्वरेता हि मां पातु निष्कामजनवल्लभः आशीविषेभ्यो दंष्टृभ्यो भूतेभ्यो वतु मां प्रभुः सर्वपापप्रशमनः पापेभ्यः पातु मां सदा अहिंसवृत्तिर्हिंसेभ्यो व्याघ्रादिभ्यो मतात्सदा राकिनीभूतप्रेतेभ्यो यक्षरक्षोभ्य एव माम् आध्यात्मिकादिदैवादिभूतकेभ्यस्त्रितापतः मारीदुःस्वप्नपीडाभ्यः पातु मां पुण्यनन्दनः कुमतेभ्यः कुदृष्टिभ्यः शस्त्रेभ्यो वतु सर्वतः दुष्टराजकुलादिभ्यो मतदावतवानलः स्त्रीद्रव्यरससंसक्त्या भक्तिज्ञानविडम्बकाः पापे प्रवर्तमाना एतेभ्यः पायात् सतां प्रियः मारणोत्सादनोन्मूलद्वेषमोहनकारकाः विश्वासघातका दुष्टा ये च स्वामित्रुहोपरे ये चाततायिनो दुष्टा ये पापा गोप्यहारिणः तान् सर्वान्नाशयत्वाशु सर्वशत्रुभयङ्करः क्षेत्रवित्तादिहरणबन्धनादिभयप्रदाः ईतयो विविधाकारा ये चान्ये दुष्टजातयः ये चौरावसुहर्तारः शत्रवो ये च हिंसकाः साधुभीतिकरा दुष्टाः शस्त्रपातादिदुःखदाः ते सर्वे संक्षयय्यान्तु श्रीहरेर्नाम कीर्तनात् यन्त्रमन्त्रकरा दुष्टा नृपामात्याश्च दुर्हृदः ये च कार्यविलोक्तारो ये खलाः परवञ्चकाः ये क्रूरादुष्टकर्माण आभिचाररतास्तथा महाक्लेशकराम्लेच्छा वृषलाः पापकारकाः छिद्रान्वेषरता नित्यय्येऽस्मान् बाधितुमुद्यताः ते सर्वे संशयय्यान्तु नाम सङ्कीर्तनात् प्रभोः वातिकाः पैत्तिका घोरा श्लैष्मिका सान्निपातिकाः एकाहिका द्व्याहिकाश्च त्र्याहिकाश्च महाज्वराः चातुर्थिकाः पाक्षिकाश्च मास्याः षाण्मासिकाश्च ये सांवत्सरा दुर्निवार्या ज्वराः परमदारुणाः माहेश्वरा वैष्णवाश्च देहेन्द्रियासु कम्पनाः ते सर्वे संशयय्यान्तु सहजानन्दनामतः स्वाप्निका ये महोत्पादा वृद्धबालग्रहाश्च ये अपस्माराश्च कौष्माण्डाः पूतना मातृकादयः दिवाचरा रात्रिचरा ये च सन्ध्यासु दारुणाः ते सर्वे विलयय्यान्तु नारायणरवाहताः उद्भिजाश्चाण्डजाश्चैव स्वेदजाश्च जरायुजाः
येस्मान् बाधितुमिच्छन्ति सन्ध्यासु च दिवानिशि ते सर्वे स्वामिनाथस्य नामग्रहणभीरवः दूरादेव विनश्यन्तु विनष्टगतिपौरुषाः अनुक्तमपि यत्स्थानम् शरीरेऽन्तर्बहिश्च यत् तत्सर्वम् पातु मे देवदेवेशो भक्तिधर्मजः वज्रात्सारतरम् चेदम् शरीरम् कवचावृतम् बाधाशतमि निर्मुक्तमस्तु मे भयवर्जितम् वध्वेदम् कवचम् दिव्यमभेद्यमखिलेशितुः विचरामिति वा रात्रौ निर्भयेनान्तरात्मना इत्येतत्कथितम् वर्म श्रीहरेः परमाद्भुतम् सर्वपापप्रशमनमाधिव्याधिविनाशनम् सर्वशान्तिकरम् गोप्यम् समस्तभयनाशनम् विषयार्थप्रदम् नृणाम् भुक्तिमुक्तिप्रदायकम् नैतत्खलाय दातव्यन्दम् भिने भिन्नसेतवे आसुरी सम्पद्युक्ताय नास्तिकाय न कर्हिचित् न लोलुपाय भक्ताय न भक्तद्रोहकारिणे न शुष्कज्ञानिने देयम् भगवन्निन्दकाय च श्रद्दधानाय भक्ताय चास्तिकाय न सूयवे निर्मत्सराय दातव्यम् हरितज्जनप्रेयसे विलिख्य कवचम् चेदम् यस्तु सन्धारयेत् पुमान् कण्ठे वा दक्षिणे बाहौ जयस्तस्य पदे पदे यः पठेत् शृणुयाद्भक्त्या श्रावयेद्भक्तसन्निधौ न तस्य दुर्लभम् किञ्चिद्धरि कृष्णप्रसादतः धर्मसर्गे दृढतरामति स्यान्मुक्तिदायिनी जयेत् धर्मवंशम् च श्रेयो विघ्नकरन्द्रणाम् भुक्तिम् मुक्तिम् तथैकान्तभक्तिम् चास्य प्रभावतः देहान्ते च हरेर्धामगोलोकम् प्राप्नुयाद्धि सः भूतप्रेतपिशाचा ये डाकिनी ब्रह्मराक्षसाः योगिनी यातु धान्यश्च वृद्धबालग्रहादयः रिपुकृताभिचारा ये रोगाश्चान्येऽप्युपद्रवाः ते युतावर्तनादस्य नश्यन्ति नात्र संशयः पञ्चावृत्त्या प्रतिदिनमिष्टदम् स्यान्नृणामिदम् गृहिभिस्त्यागिभिर्भक्तैः पठनीयम् प्रयत्नतः इति परमपवित्रम् सर्वदा धारणीयम् कवच परमभेद्यम् सर्वशस्त्रास्त्रपूगैः जनिमृतिभयहारिब्रह्मधामप्रदातृ सकलजनसमूहैः सर्वदा कीर्तनीयम्।